चिकित्स्यतां प्रतिदिनं भिक्षौषधं भुज्यताम् स्वाद्वन्नं न तु याच्यतां विधिवशात् प्राप्तेन सन्तुष्यताम् शीतोष्णादिविषह्यतां न तु वृथा वाक्यं समुच्चार्यताम् औदासीन्यमभीप्स्यतां जनकृपानैष्ठुर्यमुत्सृज्यताम् एकान्ते सुखमास्यतां परतरे चेतः समाधीयताम् पूर्णात्मासु समीक्ष्यतां जगदिदं तद्बाधितं दृश्यताम् प्राक्कर्म प्रविलाप्यतां चितिबलान्नाप्युत्तरैश्लिष्यताम् प्रारब्धं त्विह भुज्यतामथ परब्रह्मात्मना स्थीयताम् प्रारब्धं त्विह भुज्यतामथ परब्रह्मात्मना स्थीयताम्। एते श्लोकाः प्रतिदिनं गृह्यन्ते चेत् अस्माकम् अभ्यासः अपि भवति। इदानीं प्रत्यक्षं पाठनं प्रति गच्छामः। अहम् एकं स्क्रीन् भवतां सर्वेषां कृते शेर् करोमि। किमपि प्रष्टव्यमस्ति वा केनापि? नास्ति। दृश्यते? दृश्यते महोदय। अस्तु। एकवारम् अन्वयं साधयामः। पृष्ठतः गन्तव्यं स्वामीजी, स्क्रीन् पृष्ठतः गच्छतु। इदानीम् आङ्ग्लेयमेव दृश्यते। आम्, एतद्वा? सम्यक्। एकवारं वयम् अन्वयं साधयामः। बहु सरलमस्ति। तस्मात् पूर्वं पदच्छेदः। वेदो अत्र सन्धिः इति कारणात् वेदो अस्ति वेदः। वेदः नित्यम् अधीयताम्। तदुदितं, तदुदितं समस्तपदमस्ति, अन्यथा तत् उदितमिति न, समस्तमस्ति, अतः तदुदितं। तेन उदितं तदुदितं समस्तमस्ति। तदुदितं कर्म स्वनुष्ठीयताम्। अत्र सु उपसर्गपूर्वक अनु उपसर्गपूर्वक ष्ठागतिनिवृत्तौ धातुः लोट्लकारे स्वनुष्ठीयताम्, तो सु अनुष्ठीयताम्। तेन ईशस्य विधीयताम् अपचितिः काम्ये मतिः त्यज्यताम्। पापौघः परिधूयताम् भवसुखे दोषः अनुसन्धीयताम्। व्यवसीयताम् निजगृहात् आत्मेच्छा इति एकम् आत्मेच्छा व्यवसीयताम् निजगृहात् तूर्णं विनिर्गम्यताम्। इति पदच्छेदः। अन्वयः बहु सरलम् अस्ति। अन्वयं कर्तुं किमस्ति, यावन्ति क्रियापदानि भवन्ति, मुख्य क्रियापदानि, तावन्ति वाक्यानि भवन्ति। अत्र वयं पश्यामः अधीयताम् इति मुख्यं क्रियापदमस्ति लोट्लकारे। अनुष्ठीयताम्, विधीयताम्, त्यज्यताम्, परिधूयताम्, अनुसन्धीयताम्, व्यवसीयताम्, विनिर्गम्यताम्। अतः तावन्ति वाक्यानि भवन्ति।
इत्युक्ते अत्र उपदेशवाक्यानि तावन्ति सन्ति, यावन्ति क्रियापदानि सन्ति तावन्ति वाक्यानि, तानि सर्वाणि उपदेशवाक्यानि भवन्ति। अन्वयदृष्ट्या पश्यामः तर्हि वेदः नित्यम् अधीयताम् इति एकम्, तदुदितं कर्म स्वनुष्ठीयताम् इति एकम्, तेन ईशस्य अपचितिः विधीयताम् इति एकम्, काम्ये मतिः त्यज्यताम् इति एकम्, पापौघः परिधूयताम् इति एकम्, भवसुखे दोषः अनुसन्धीयताम् इति एकम्, निजगृह आत्मेच्छा व्यवसीयताम् इति एकम्, निजगृहात् तूर्णं विनिर्गम्यताम् इति एकम्। एवम् अन्वयक्रमः अस्ति। सामान्यः अर्थः अस्ति वेदः नित्यम् अधीयताम्, अर्थात् नित्यं वेदानाम् अध्ययनं करणीयम्। तदुदितं वेदैः उदितं, तदुदितं तेभ्यः तैः उदितम् अस्माकं कृते, तदुदितं कर्म सुअनुष्ठीयताम्, अर्थात वेदोक्तं यत् कर्म अस्ति तत् अस्माभिः अस्माकं जीवने सम्यक् अनुष्ठातव्यम्, तेषां कर्मणां सम्यक् अनुष्ठानं करणीयम्। अनुष्ठानं करणीयम् इत्युक्ते तानि कर्माणि अस्माभिः जीवने करणीयानि। अस्तु, तैः कर्मभिः किं? तेन ईशस्य अपचितिः विधीयताम्, कर्मभिः ईश्वस्य अपचितिः, अपचितिः इत्युक्ते पूजा सेवा, अप उपसर्गपूर्वक ची धातु अस्ति, अपचितिः अनन्तरं तिन् प्रत्ययः अस्ति, अपचितिः अपचितिः विधीयताम्, अर्थात पूजा करणीया। काम्ये मतिः त्यज्यताम्, काम्ये अर्थात अस्माकं बहव्यः कामनाः भवन्ति, ताः कामनाः अस्मान् एतस्मिन् जगति एव स्थापयन्ति। पुनः सर्वाः कामनाः जीवने अपेक्षिताः न सन्ति। अनपेक्षिताः कामनाः अस्मान् अधिकाधिकं कार्ये व्यस्ततायां दुःखे तत्रैव नियोजयन्ति। अतः तादृशकामनानां या मतिः अस्ति, बुद्धिः अस्ति, सा बुद्धिः त्यक्तव्या। काम्ये काम्यकर्मे काम्यकर्मणि मतिः त्यज्यताम्। पापौघः परिधूयताम्, पापानां समूहः, पापौघः समुद्रः, तत् तानि पापानि अस्माभिः अपनेतव्यानि, प्रक्षालितव्यानि इत्यर्थः। भवसुखे दोषः अनुसन्धीयताम्, भवः इत्युक्ते संसारः, तो भवसुखे अर्थात् संसारसुखे, संसारे वयं यत् सुखं पश्यन्तः भवामः तानि सर्वाणि सुखानि तेषां वास्तविकता का अस्ति तद् ज्ञातव्यं। वास्तविकतां पश्यामः चेत् तत्र दोषः अस्माभिः दृश्यते। यथा पापम् इति दुःखस्य कारणं पुण्यम् इति सुखस्य कारणं भवति, परन्तु पुण्यम् इत्यस्मात् कारणात् यत् सुखं प्राप्यते तदेव सुखं पुनः अस्मान् कर्मणि वारं वारम् आकर्षयन्ति। अतः तत्र दोषः द्रष्टव्यः। आत्मेच्छा व्यवसीयताम्, आत्मनः इच्छा आत्मेच्छा इत्युक्ते आत्मा इत्युक्ते चैतन्यम्, चैतन्यम् इत्युक्ते ब्रह्म। तो ब्रह्म चैतन्यं यदस्ति तस्य एव इच्छा करणीया, अर्थात् आत्मनि स्थातुम् अस्माभिः प्रयत्नः करणीयः, तत् प्राप्तुम् अस्माकम् इच्छा भवेत्। तदर्थं किं करणीयमस्ति? निजगृहात् तूर्णं विनिर्गम्यताम्, अर्थात् स्वगृहात् तूर्णं शीघ्रं बहिर्गन्तव्यम् इति यत् कथनमस्ति तस्य गूढार्थं वयम् अनन्तरम् अवगच्छामः। अत्र सर्वाणि अपि वाक्यानि सूत्रात्मकवाक्यानि सन्ति। यथा ब्रह्मसूत्रे
एकैकं सूत्रमस्ति अथातो ब्रह्म जिज्ञासा इति उक्तं चेत् केवलं सूत्रमात्रेण अस्माभिः अर्थः न बुध्यते। अतः किं करणीयं भवति, प्रत्येकं वाक्यं स्वीकृत्य इदानीं वयं किञ्चित् विस्तारेण विचारं कुर्मः। प्रथमं वेदः। वेदः इत्युक्ते विदृलि धातुः अस्ति, ज्ञानार्थे अस्ति, ज्ञाने। तो वेदः इति शब्दस्य निष्पत्तिः यदा भवति तदा अत्र कृदन्ते घञ् प्रत्ययेन वेदः इति शब्दस्य निर्माणं भवति। तेन वेदः इत्युक्ते ज्ञानं, ज्ञानम् अर्थात् ज्ञानराशिः एव। सायणाचार्यः एतस्मिन् विषये अर्थं कथमिति सः सूचयति। इष्टप्राप्तिः अनिष्टपरिहारः इत्यनयोः अलौकिकोपायस्य ज्ञानं यस्मात् भवति सः वेदः। इष्टप्राप्तिः, वयं यदिच्छामः तत् तस्य प्राप्तिः, अर्थात् प्रत्येकमपि मनुष्यः सुखमिच्छति, तस्मात् सः सुखं प्राप्तुं प्रयतते। परन्तु सुखं प्राप्तुं के उपायाः सन्ति? सांसारिक उपायाः ये सन्ति तान् वयं जानीमः, तेषां कृते विशेषज्ञानस्य आवश्यकता नास्ति। परन्तु एतत् यत् संसारः एषः अस्ति, एषः लोकः, एतस्मात् परमपि अन्ये लोकाः सन्ति, तत्र अन्यानि अपि सुखानि सन्ति, तत्र कर्मणाम् अभावः अपि अस्ति, कर्माणि नावश्यकानि तथापि सुखं दातुं लोकाः सन्ति। तान् लोकान् प्राप्तुं यदि इच्छति तर्हि तस्य कृते एतस्मिन् लोके यत् ज्ञानं तत् पर्याप्तं नास्ति, अतः अलौकिक ज्ञानम् आवश्यकम्। तेषां ज्ञानं वेदानां द्वारा सम्भवति। एतस्मिन् लोके अपि कानिचन वस्तूनि तथा सन्ति येषां ज्ञानं न शक्यते, तदपि अलौकिकमेव अस्ति। उदाहरणं यथा वयं सुखं कथं प्राप्स्यामः? सुखस्य अनुभूतिः अस्ति, परन्तु सुखं कथं प्राप्यते? सामान्य पदार्थानां द्वारा तु अस्माकं ज्ञानं सम्भवति, परन्तु विशेषं किमपि सुखं प्राप्तव्यम्। उदाहरणं यथा कोऽपि किमपि न वदति, कर्म किमपि नास्ति, कार्यं नास्ति, तथापि सः अस्माकं पुरतः विद्यमानः चेत् किंचन विशिष्टं सुखम् अनुभूयते। तत् किम्? अस्तु इति एकं। द्वितीयमस्ति, कश्चन किमपि कर्म करोति, उदाहरणं यथा पर्जन्ययागः। इदानीं पर्जन्ययागः, यागेन वृष्टिः भविष्यति इति ज्ञानं कथं भवेत्? वृष्टिः चेत् जनानां लोकानां सुखाय भवति, सर्वे सुखं प्राप्नुवन्ति। अतः तस्य सुखस्य अनुभूत्यर्थं वृष्टिः आवश्यकी, वृष्ट्यै यागः आवश्यकः। यागेन वृष्टिः भवेत् इति ज्ञानं कथं प्राप्यते? अतः तादृशं ज्ञानम् अलौकिकं ज्ञानम् इति उच्यते। तस्मात् आचार्यः सायणाचार्यः वदति, इष्टप्राप्तिः अनिष्टपरिहारः इत्यनयोः अलौकिकोपायस्य ज्ञानं यस्मात् भवति सः वेदः। अस्तु इति वेदशब्दस्य अर्थः। इदानीं वेदाः अपौरुषेयाः सन्ति, अर्थात् पुरुषैः कृताः न सन्ति। पुरुषद्वारा क्रियते चेत् पौरुषं, पुरुषद्वारा न कृतम् अर्थात् परमात्मना कृतं चेत् अपौरुषेयम्। वयं जानीमः वेदानाम् उत्पत्तिः परमात्मा द्वारा अस्ति।
आदौ यदा सृष्टेः उत्पत्तिः भवति तदा वेदानाम् अपि उत्पत्तिः तदा एव भवति। यदा सृष्टेः नाशः भवति तदानीं वेदानां नाशः न भवति। वेदाः सूक्ष्मतया तथैव तिष्ठन्ति। पुनः यदा सृष्टि उत्पद्यते पुनः ते वेदाः तथैव। अतः ईश्वरकृताः सन्ति। परन्तु वयं कथं प्राप्तवन्तः? तदानीम् आचार्याः वदन्ति ऋषयः मन्त्रद्रष्टारः। ये ऋषयः सन्ति ते मन्त्रान् द्रष्टुम् अस्माकं समक्षम् उपस्थापितवन्तः। अतः मंत्रकर्तारः न परं मंत्रद्रष्टारः सन्ति। वेदाः अपौरुषेयाः, मंत्रान् ऋषयः प्राप्य अस्माकं समक्षम् उपस्थापितवन्तः। ते वेदाः चत्वारः सन्ति। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति वयं जानीमः। तेषां 6 अङ्गानि अपि सन्ति। शिक्षा, कल्पो, व्याकरणं, निरुक्तं, छन्दो, ज्योतिषं। शिक्षा, कल्प, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषम् इति तेषां 6 अङ्गानि सन्ति। तथैव विशेषतः ज्ञातव्यम्। अत्र वक्तुं बहु सर्वमस्ति, अतः वयं किञ्चित् सूक्ष्मतया एव परिचयं प्राप्य अग्रे गच्छामः। वेदानां समग्रा या राशिः अस्ति तस्य भागत्रयं कर्तुं शक्नुमः। एकः भागः भवति कर्मकाण्डं, द्वितीयः भागः भवति उपासनाकाण्डं, तृतीयः भागः भवति वेदान्तम् अर्थात् ज्ञानकाण्डम्। इदानीं कर्मकाण्डं यदस्ति तस्मिन् संहिताभागः, ब्राह्मणभागः इति भागद्वयम्। संहिताभागे किमस्ति? अस्माभिः अस्माकं काम्यम् अर्थात् इच्छाः यत् इच्छामः तत् पूरयितुं कानि कर्माणि करणीयानि, किं सुखं प्राप्तुम् इच्छामः तदर्थं किं कर्म कर्तुम् अस्ति, पुनः तस्य कर्मणः अर्थात् कर्म कर्तुं विधिः कः, एतत् सूचितं भवति संहितायाम्। संहितायां यद् सूचितम् अस्ति तेषामेव विस्तृत ज्ञानं, विस्तरेण चर्चा, सविस्तारं चर्चा तत् भवति ब्राह्मणभागे। एतदभवत् कर्मकाण्डं। द्वितीयमस्ति उपासनाकाण्डम्। उपासनाकाण्डं यदस्ति तद् उपासनाकाण्डम् अर्थात् आरण्यकविभागः। आरण्यकम्। अत्र वानप्रस्थानां कृते आदेशाः भवन्ति, उपासनाः विहिताः भवन्ति, तेषाम् उपदेशः भवति कथम् उपासना करणीया। अतः उपासनाकाण्डम् इति उच्यते। तृतीयः भागः अस्ति ज्ञानकाण्डं। ज्ञानकाण्डे उपनिषदः सर्वाः आगच्छन्ति, यत्र जीवात्म ब्रह्मैक्य ज्ञानं यैः अथवा याभिः उपनिषद्भिः प्राप्यते, सः विभागः भवति उपनिषद् विभागः ज्ञानकाण्डम् इति। अत्र एकं द्रष्टव्यमस्ति, वेदानां 80% अर्थात् 80% भागः कर्मकाण्ड भागः अस्ति। शिष्टेषु 20% 16% भागः उपासनाकाण्डस्य। केवलं 4% ज्ञानकाण्डे भवति, अर्थात् उपनिषत् यत्र वर्तते। अत्र एतदहं किमर्थं वदन् अस्मि, यतः अस्माकं सर्वेषामपि किञ्चन एकः वेदः भवति, तस्मिन् वेदे शाखाः भवन्ति। प्रतिशाखम्
एका उपनिषत् भवति, अस्माकं गोत्रानुगुणं शाखाः भवन्ति, अतः अस्माकं सर्वेषां किंचन गोत्रं भवति, तत् गोत्रं ऋषिसम्बद्धं, ऋषयः शाखासम्बद्धाः, शाखायाम् उपनिषत्, अतः यावन्त्यः शाखाः सन्ति तावन्त्यः उपनिषदः अपि सन्ति। एवं चेत् अस्माकं का शाखा किम् उपनिषद न्यूनातिन्यूनं तद् उपनिषद् अस्माभिः श्रोतव्यं ज्ञातव्यम्। अन्यानि सर्वाणि कर्माणि यानि सन्ति तानि त्यजामः चेत् तदेकम् आवश्यकं भवति जीवने। अस्तु, इदानीम् एतस्मिन् काले वयं न जानीमः, अस्माकं प्रायः सर्वे न जानन्ति, केचन जानन्ति परन्तु प्रायः न जानन्ति किं गोत्रं, का उपनिषदिति, पुनः तत् पठितुं का व्यवस्था। एतस्मिन् काले साम्प्रतं सा व्यवस्था नास्ति इति सत्यमस्ति, परन्तु सद्ग्रन्थानां पठनम् अस्माभिः करणीयं। तत् पठितं चेत् वेदाः पठिताः इति वक्तुं शक्यते, यतः वेदानुसृतमेव स्मृतयः सन्ति। वेदः इत्युक्ते श्रुतिः, तदनुसृतमेव स्मृतिः, स्मृतिः इत्युक्ते पुराणादिग्रन्थाः, ते सर्वेपि ग्रन्थाः वेदान् एव अनुसरन्ति। अतः स्मृतिग्रन्थानाम् अध्ययनं कृतं चेत् अस्माभिः वेदाध्ययनं कृतम् इति वक्तुं शक्यते। एतत् किमस्ति? वेदानाम् अध्ययनं कृत्वा किं भवति, किं साध्यते? एकं तु जीवनस्य ध्येयं निश्चेतुं वेदानाम् अध्ययनं। जीवनस्य लक्ष्यं किं भवेत्? सामान्य लक्ष्यानि संसारस्य सन्ति, परन्तु जीवनस्य वास्तविकं लक्ष्यं किं भवेत्? वयं जानीमः चत्वारः पुरुषार्थाः सन्ति, धर्मः, अर्थः, कामः, मोक्षमिति, मोक्षः। चत्वारः पुरुषार्थाः सन्ति। सामान्यतः सर्वेषां मनुष्याणां जीवनलक्ष्यम् एतेषु चतुर्षु पुरुषार्थेषु एव भवन्ति, पंचमं किमपि नास्ति। यत् किमपि प्राप्तुं कामान्तर्गतं, पुण्यकार्यं कर्तुं धर्मान्तर्गतं, धर्मं कर्तुं यत् किमपि प्राप्तुं यद् आवश्यकं तद् अर्थान्तर्गतम्, अर्थात् धनम्। एते त्रयः अपि पुरुषार्थाः जगदन्तर्भूताः भवन्ति, संसारे एव अस्मान् स्थापयन्ति। एतस्मात् बहिर्गन्तव्यं चेत् चतुर्थः पुरुषार्थः अस्ति मोक्षपुरुषार्थः। सर्वेषां कृते तद् निश्चयेन एकस्मिन् दिने तत्र एव प्राप्तव्यम् अस्ति। यः यदा अवगच्छति तदा सः शीघ्रमेव लक्ष्यं प्राप्नोति। सर्वैः एकस्मिन् दिने जीवने अर्धवृत् करणीयं भवत्येव। यावत् कालपर्यन्तं सः मोक्षपुरुषार्थं प्रति गतिं न करोति तावत् कालपर्यन्तं संसारे तिष्ठति, तत्र सन्देहः नास्ति। अतः जीवनस्य परमं लक्ष्यं किम् अस्ति? तर्हि परमपुरुषार्थः मोक्षः एव जीवनस्य परमं लक्ष्यम् अस्ति। वेदाध्ययनेन मोक्षविषये अवगच्छति, जानाति, अतः तस्य ध्येयं प्राप्तुं, ध्येयं निश्चेतुं वेदाध्ययनं तत्र बहु सहायभूतं भवति। ध्येयः ज्ञातश्चेत् ध्येयप्राप्तेः मार्गः ज्ञातव्यः, तदपि वेदाध्ययनेन। मार्गः ज्ञातः चेत् कर्तव्यं किम् अकर्तव्यं किम् इति ज्ञातव्यं भवति। अतः तद् ज्ञातुं वेदाध्ययनम् आवश्यकं। जीवनमूल्यानि प्राप्तुं वेदादीनाम् अध्ययनम् आवश्यकं भवति। एतानि कारणानि सन्ति। अस्तु, वयम् इदानीं वेदाध्ययनं कर्तुं तु न शक्नुमः, तर्हि किं कर्तुं शक्यते? यतः अत्र किम् उक्तमस्ति? वेदः नित्यम् अधीयताम्।
नित्यं सर्वदा वेदानाम् अध्ययनं करणीयम्। अतः सर्वदा करणीयं चेत् किं कर्तुं शक्यते? अस्माकं समीपे, यतः इदानीम् एषः कलियुगः अस्ति, कलियुगे किं प्राप्यते इति द्रष्टव्यम्। अस्माकं समीपे तथापि अन्यूनं भगवद्गीता अस्ति। भगवद्गीता विषये यथा उक्तमस्ति, सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत् यदुक्तमस्ति। अर्थात भगवद्गीता सर्वासामपि उपनिषदां सारः अस्ति। भगवद्गीतां पठामः चेत् सर्वाः अपि उपनिषदः पठिताः इति भवन्ति। अतः भगवद्गीतायाः अध्ययनं कर्तुं शक्नुमः। तत्तु एतस्मिन् काले सुलभमस्ति। वेदानां ऋग्वेदादीनाम् अध्ययनं यदि सुलभं नास्ति इति वक्तुं शक्यते, परम् एतत् अध्येतुं सुलभमस्ति। अन्यत् किं कर्तुं शक्यते? भागवदादि कथाः सन्ति, पुराणानि सन्ति। श्रीमद्भागवत पुराणमस्ति, रामायणमस्ति, महाभारतादि ग्रन्थाः सन्ति। एतेषाम् अध्ययनं कर्तुं शक्नुमः। प्रतिदिनं स्तोत्ररूपेण किञ्चित् पाठं कर्तुं शक्नुमः। एवं शास्त्राध्ययनेन कर्मणां ज्ञानं भवति इति प्रथमं सोपानं भवति। शास्त्राध्ययनं कुर्मः, तेन अर्थात वेदाध्ययनम् इत्युक्ते वेदान् अनुसरन्ति स्मृतिग्रन्थाः। तेषां स्मृतिग्रन्थानाम् अध्ययनेन वेदेषु यदुक्तमस्ति कर्तव्यम् अकर्तव्यम् इति सर्वेषां बोधः प्राप्यते। तेन तत्पठनेन तत्करणेन अस्माकं कर्मणां ज्ञानं भवति। अतः तानि कर्माणि ज्ञात्वा अग्रे किं करणीयं तदर्थं द्वितीयं वाक्यम् अत्र भगवान् शंकराचार्यः वदति, तदुदितं कर्म स्वनुष्ठीयताम्। तदुदितं तदुदितम् उदितम् इत्युक्ते कथितम् उक्तम्। तत् कथितम् इत्युक्ते वेदाः यदुक्तवन्तः, अर्थात वेदैः उक्तं कर्म स्वनुष्ठीयताम्, सुअनुष्ठीयताम्। सु इत्युक्ते सुष्ठु, सुष्ठु अनुष्ठीयताम् इति स्व अनुष्ठीयताम्। सुष्ठुतया सम्यक्तया तेषाम् अनुष्ठानं करणीयम्। अस्तु, इदानीं तद्विषये केवलम् एतद् एकं सामान्यम् अर्थं पश्यामः चेत् न ज्ञायते। सुष्ठु अनुष्ठीयताम् इत्युक्ते किम्? इत्युक्ते अत्र वेद विहित कर्माणि यानि सन्ति तानि कर्माणि ज्ञात्वा तेषां सम्यक् आचरणम्, तेषां कर्मणां जीवने सम्यक् आचरणम्। ज्ञानं प्राप्य स्वजीवने सम्यक् आचारः आचरणं, तदा एव अध्ययनस्य सार्थकता भवति। उदाहरणं यथा कश्चन वदति, अहम् उपमा निर्मातुम् इच्छामि। अस्तु, उपमा निमित्तं रेसिपी उच्यते। उक्त्वा कार्यं समाप्तम्। श्रुत्वा अपि कार्यं समाप्तं चेत् कथनस्य किमपि प्रयोजनं नास्ति। श्रुत्वा पुनः यत् रेसिपी उक्तमस्ति तदनुसारं तस्य निर्माणं करणीयम्। आचरणं, प्रैक्टिकल व्यवहारः आवश्यकः। न करोति चेत् तत्सर्वं नष्टं भवति, ज्ञानमपि न तिष्ठति। अतः वेदैः यदुच्यते तेषां जीवने यदि आचरणं न कुर्मः तर्हि वेदाध्ययनस्य प्रयोजनं सिद्धं न भवति।
अतः अध्ययनस्य सार्थकता तत्रैव अस्ति यत् पठितं तस्य जीवने आचरणम्। अस्तु, अत्र कर्म इति पदमागतमस्ति। कर्म इत्युक्ते किं? तदुदितं वेदैः उदितं यत् कर्म तत्र स्वजीवने सुष्ठुरूपेण अनुष्ठीयताम्, तेषाम् अनुष्ठानं करोतु इति यदा उक्तं तदा कर्माणि इति कर्म इति ज्ञातव्यं। कर्माणि कति विधानि सन्ति? कर्माणि एकं तु नित्यकर्म, द्वितीयं नैमित्तिककर्म, तृतीयं काम्यं कर्म, चतुर्थं प्रतिषिद्धकर्म, पंचमम् अस्ति प्रायश्चित्तकर्म। नित्यकर्म इत्युक्ते संध्यावन्दनादीनि, नैमित्तिककर्म इत्युक्ते निमित्तं प्राप्य यत्किमपि कर्म क्रियते, काम्यं कर्म इत्युक्ते अस्माकं या कापि इच्छा अस्ति इच्छाः पूरयितुं क्रियमाणं कर्म, प्रतिषिद्धं कर्म इत्युक्ते यानि कर्माणि न करणीयानि इति उच्यते तानि कर्माणि जीवने प्रतिषिद्धानि भवन्ति। प्रायश्चित्तं कर्म इत्युक्ते अस्माकं कश्चन दोषः जातः, अस्माभिः कदाचित् दोषः कृतः, अपराधः कृतः, तर्हि तस्य कृते कश्चन एकः विधिः उच्यते, एवं कर्म करोतु, तत् कर्म अस्ति प्रायश्चित्तं कर्म। एवं पश्यतु, एतानि सर्वाणि कर्माणि यानि सन्ति तानि कर्माणि शास्त्रद्वारा ज्ञायन्ते। यथा नित्यकर्म अस्ति तर्हि नित्यकर्म अपि शास्त्रद्वारा ज्ञायते, अन्यानि नैमित्तिककर्माणि अपि शास्त्रद्वारा ज्ञायन्ते। अतः एतेषां कर्मणां विषये अस्माकं यत् ज्ञानम् अस्ति तदनुसारम् आचरणम् अपि आवश्यकं भवति। पश्यतु, तैत्तरीय संहितायाम् उच्यते, जायमानो वै ब्राह्मणस्त्रिभिर्नवान् जायते ब्रह्मचर्येण ऋषिभ्यो यज्ञेन देवेभ्यः प्रजया पितृभ्यः। अर्थात सर्वोपि यदा जन्म प्राप्नोति तदा जन्मतः एव ऋणत्रयं स्वीकृत्य आगच्छति। प्रथमं ऋणमस्ति तस्य ऋषिऋणं, गुरुऋणं, द्वितीयं ऋणमस्ति तस्य देवऋणं, तृतीयमस्ति पितृऋणं। क्रमशः अस्ति। आरंभे विद्याध्ययनं कुर्मः, ये आचार्याः अध्यापयन्ति तान् प्रति अस्माकं किमपि कर्तव्यं भवति, काचित् कृतज्ञता भवति। अतः तद् यदस्ति तदेव, तत् कथं पूरणीयं तज्जीवने तस्य निर्णयः करणीयः। तदेव उच्यते तेभ्यः ऋणमुक्तिः, आचार्येभ्यः। अतः आचार्येभ्यः ऋणमुक्तिः, तथैव देवेभ्यः ऋणमुक्तिः यज्ञद्वारा, पितृभ्यः ऋणमुक्तिः तर्पणादि क्रियाभ्यः, श्राद्धादि कर्मभिः। एवं एतानि सर्वाणि कर्माणि यानि सन्ति तानि किञ्चित् अस्माभिः अवगन्तव्यानि भवन्ति। अतः एकैकं स्वीकृत्य किञ्चित् तद्विषये इदानीं चिन्तयामः। यथा सन्ध्यावन्दनम् इत्यादि अस्ति। सन्ध्यावन्दनम् इत्युक्ते किं करणीयं? सन्ध्यावन्दनेषु अस्माभिः वेदोक्तं सन्ध्यावन्दनं ज्ञातं चेत् सम्यक्, न ज्ञातं चेत् अन्यूनं गृहे किंचन एकं लघुमन्दिरं प्रायः अस्माकं सर्वेषां गृहे भवति। अतः प्रतिदिनं प्रातः स्नानं कृत्वा किंचित् देवार्चनं कुर्मः। अस्माकं कश्चन इष्टदेवः अस्ति, तस्य नामस्मरणं कुर्मः, स्तुतिपाठं कुर्मः। अन्यूनं 5 निमेषाः 7 निमेषाः वा 10 निमेषाः प्रातः किंचित् सायंकाले वयं तदर्थं निष्कासयामः। अस्माकं एतस्मिन् काले एतस्मिन् युगे एतत् सन्ध्यावन्दनं, सन्ध्या इत्युक्ते सायंकालः इति न, सन्ध्या इत्युक्ते सन्धिकालः। रात्रिकालस्य प्रातः कालस्य सन्धिकालः सन्ध्या, अर्थात् प्रातः सन्ध्या।
तद्वत् मध्याह्नसन्ध्यां त्यजामश्चेत् सायं सन्ध्या अस्ति, अर्थात् दिनकालस्य पुनः रात्रिकालस्य सन्धिसमयः, सन्धिवेला, सा सायं सन्ध्या। तो सायं प्रातः वा किञ्चित् वयम् एतदर्थं चिन्तयामः। बहु सामान्यमस्ति, अत्र बहु वक्तुम् अस्ति इति अहं न चिन्तयामि। अतः वंदनादि यानि कार्याणि सन्ति। पश्यतु, नित्यकर्मसु सन्ध्यावन्दनम् इति एकम्, अन्यानि कानिचन अपि कर्माणि नित्यकर्मसु आगच्छन्ति। पंचकर्माणि इति उच्यन्ते। यथा ब्रह्मयज्ञः, देवयज्ञः, पितृयज्ञः, नृयज्ञः, भूतयज्ञः, पंचविध यज्ञकर्माणि सन्ति। अस्माभिः सर्वैः स्वजीवने तेषाम् अनुष्ठानं करणीयम्। तत् किम् इति सामान्यतः वयम् इदानीं किञ्चित् सूक्ष्मं परिचयं प्राप्य अग्रे गच्छामः। अध्यापनं ब्रह्मयज्ञः, पितृयज्ञस्तु तर्पणम्, होमो दैवो बलिर्भूतो नृयज्ञो तिथिपूजनम्। अध्यापनं ब्रह्मयज्ञः, पितृयज्ञस्तु तर्पणम्, होमः दैवयज्ञः, बलिर्भूतः नृयज्ञः, अतिथिपूजनम्। दैवयज्ञः होमः, बलिर्भूतः नृयज्ञः, अतिथिपूजनम्। अतिथीनां पूजनमिति नृयज्ञः। एवं स्मृतिशास्त्रे उक्तम्। एकैकं वयं पश्यामः। अस्तु, एतानि एव पंचकर्माणि भिन्नरूपेण अपि उच्यन्ते। यथा आहूत, हूत, प्रहूत, ब्राह्म्यहूत, प्राशित इति कर्माणि सन्ति। आहूतम् इत्युक्ते जपः, हुतम् इत्युक्ते होमः, प्रहूतम् इत्युक्ते भूतबलिः, ब्राह्म्यहूतम् इत्युक्ते ब्राह्मणपूजनं, प्राशितम् इत्युक्ते पितृतर्पणम् इति अन्यानि अपि तेषां नामानि सन्ति। अत्र ब्रह्मयज्ञः इत्युक्ते किम्? किञ्चित् संक्षेपेण, ते ऋषिऋणमुक्तिः गुरुऋणमुक्तिः ब्रह्मयज्ञद्वारा सम्भवति। यत्किमपि अस्माभिः पठितमस्ति, शास्त्राणि पठितानि सन्ति, तद् ज्ञातमस्ति, तेषां पुनः समाजाय दानम्। अर्थात् वयम् अध्ययनं कृतवन्तः, अन्यान् अध्यापयामः। यथा बहवः संस्कृत संभाषणं पठित्वा संस्कृत संभाषणं पाठयन्ति। एतदस्ति ऋषिऋणात् मुक्तिः। व्याकरणं पठित्वा व्याकरणं पाठयन्ति, न्यायं पठित्वा न्यायं पाठयन्ति, तर्कशास्त्रं पठित्वा तर्कशास्त्रं पाठयन्ति। पुनः केचन रामायणं पठित्वा उपदेशं कुर्वन्ति, पाठयन्ति च उपदेशमपि कुर्वन्ति, उपदिशन्ति। भागवतं पठित्वा भागवत कथा द्वारा लोकानां मनस्सु उत्तमरीत्या ईश्वरं प्रति भावनानां निर्माणं कुर्वन्ति। तस्मात् तेषां जीवने आध्यात्मिकता आगच्छति, ते अध्यात्मपथं प्रति अग्रे गच्छन्ति। उत्तमः उपायः, अर्थात् अध्ययनात् अध्ययनं, यत्किमपि अधीतमस्ति तत् अन्येभ्यः दानं। तत्र यदि पुराणादीनाम् अध्ययनमस्ति तर्हि समाजाय कथारूपेण प्रवचनरूपेण उपस्थापनं समाजस्य पुरतः। एवं एतदस्ति ब्रह्मयज्ञः। अत्र स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् इति तैत्तरीयके उच्यते। अर्थात भागवत कथादीनां प्रवचनं ज्ञानम् एतद् यदि वयं कुर्मः तर्हि एतद् अस्माकं कृते ऋषिऋणात् मुक्तेः साधनं भवति।
वर्तमान युगे अन्यत् किं कर्तुं शक्यते तर्हि स्तोत्रपाठः कर्तुं शक्यते, भगवद्गीता पाठः पठनं वा, रामायणस्य पाठः, सुन्दरकाण्ड पठनं, बहुषु तत्र एतत् क्रियते, भागवत चर्चा, रामायणादि ग्रन्थानां चर्चा। एवं एते उपायाः सन्ति। तदुदितं कर्म सनुष्ठीयताम् इति यदुक्तं तदर्थम्। अर्थात शास्त्र ज्ञानं प्राप्य शास्त्र ज्ञानेन यानि कर्माणि अस्माभिः ज्ञातानि सन्ति तेषां कर्मणां स्वस्वजीवने सम्यक्तया अनुष्ठानं सम्यक् कर्तुं प्लानिंग भवेत्, आयोजनं भवेत् इति अस्ति द्वितीयस्य सूत्रात्मकवाक्यस्य अर्थः। तृतीयं वाक्यमस्ति, इतोपि अन्यदवशिष्टमस्ति। अहं पञ्चकर्माणि इति उक्तवान् आसम्। ब्रह्मयज्ञः, ब्रह्मयज्ञ अनन्तरम् आगच्छति देवयज्ञः। देवयज्ञः इत्युक्ते किम्? इष्टदेवोपासनायां क्रियमाणः होमः इति देवयज्ञः। देवाः द्विधा भवन्ति, नित्याः भवन्ति, नैमित्तिकाः अपि भवन्ति। नित्यदेवानां पूजा इति एकं भवति, अनन्तरं कादाचित् काले देवानां पूजा इति एकं भवति। तत् नित्यपूजायाम् इष्टदेवस्य पूजा इति नित्यपूजायाम् आगच्छति। अतः इष्टदेवानां कृते पूजा, उपासना, अर्चना, तेषां कृते होमः, यथा बहवः गायत्री होमम् इत्यादिकं कुर्वन्ति गृहे, एवं शान्ति होमः इत्यादि। नित्याः देवाः के सन्ति? तर्हि 11 रुद्राः सन्ति, वसुगणाः सन्ति, इन्द्रादयः, एते सर्वे नित्यदेवाः सन्ति। अनित्याः के? नैमित्तिकाः। अनित्याः न, नैमित्तिकाः के? गृहदेवता, ग्रामदेवता, वनदेवता, एतेषामपि वर्षे कदाचित् पूजा करणीया भवति। पूजा क्रियते चेत् गृहे शान्तिः भवति, ग्रामे शान्तिः भवति, ग्रामात् बहिः अपि शान्तिः लभ्यते। अस्तु, देवयज्ञे अग्निः, प्रजापतिः, इन्द्रः, धन्वन्तरिः, वैश्वदेवः, एतेषां समिधया होमः क्रियते। तथैव अन्येऽपि देवाः सन्ति। अस्तु, इदानीं तद् प्रायः अस्माकं कृते साम्प्रतिकं नास्ति, तत् सर्वं कर्तुं न शक्यते, परन्तु न्यूनातिन्यूनं वयं धूपं, दीपं, किञ्चित् शक्यं चेत् काश्चन आहुतयः यदि शक्यं, एतत् सर्वं वयं कर्तुं शक्नुमः। अतः देवयज्ञे एतेषां समावेशः, एतत् क्रियते चेत् देवर्णात् मुक्तिः भवति। तथैव पितृयज्ञः। पितृयज्ञः इत्युक्ते पितृतर्पणं, श्राद्धकर्माणि, तदर्थं कानिचन स्थानानि सन्ति। जीवने समयं प्राप्य तत्र तत्र गत्वा, यथा मातॄणां कृते मातृगया, पितॄणां कृते पितृगया। बद्रीनाथ क्षेत्रं यदा कदाचित् भवन्तः आगच्छन्ति भारतं प्रति, तर्हि बद्रीनाथ क्षेत्रे तत्र कपालक्षेत्रमस्ति, गंगा, तत्र गंगातटे एव। कपालक्षेत्रे श्राद्धकर्म यदा क्रियते तदा सर्वकर्मभिः मुक्तिः भवति। पितरः पूर्णतः तृप्ताः मुक्ताः भवन्ति। पितृमुक्तिः किमर्थम् आवश्यकी अथवा पितृसन्तोषः आवश्यकं नास्ति। सर्वेषां पितॄणां तथा केचन दोषाः स्युः, परम् एतानि कर्माणि क्रियन्ते चेत् तदस्माकं जीवने लाभः भवति। पारिवारिकक्लेशः कदाचित् यदि कस्यचित् गृहे कस्यचित् मरणं योग्यरीत्या न जातम् इति चिन्तयामः, तदा तस्मिन् गृहे तस्य आत्मनः इत्युक्ते जीवात्मनः ऊर्ध्वगतिनिमित्तं बाधा भवति। सः जीवात्मा ततः तत् क्लेशं परिहृत्य अग्रे गन्तुम् इच्छति, परन्तु मार्गं न प्राप्नोति। तदा साहाय्यम् इच्छति। यदा साहाय्यम् इच्छति तदा तदर्थं
तस्मिन् परिवारे ये जाताः इत्युक्ते सन्ततयः सन्ति ते एव सहायं कर्तुं शक्नुवन्ति। अतः परिवारे सह स्वस्य उपस्थितिं सूचयितुं बहुविध आयासं करोति, भिन्न भिन्न रूपेण। कदाचित् मानसिक आयासं करोति, अतः मनसि उद्विग्नताम् उत्पादयति। कदाचित् गृहे अन्यविध अवरोधम् उत्पादयति, बहूनां बालानां विवाहादि समस्याः भवन्ति। कदाचित् रोगद्वारा क्लेशम् उत्पादयति, अतः सामान्याः केचन तथा रोगाः रोगपीडिताः गृहे भवन्ति। एवं बहवः अपायाः सन्ति। तेषां कृते पितृऋणं यदस्ति इत्युक्ते पितृभ्यः श्राद्धादिकर्माणि, तर्पणादिकं, पिण्डदानम् एतत् सर्वम् अति आवश्यकं भवति। अतः ये ज्योतिष्काः भवन्ति ते वदन्ति अत्र पितृदोषः इति, अर्थात् पूर्वजानां कश्चन दोषः ते दृष्ट्वा ज्ञातुं शक्नुवन्ति, तद् निवारणाय यत्नः। अतः अस्माकं नित्यजीवने यद् एतदपि ऋणमुक्तिः अस्ति, पितृऋणमुक्तिः, तदपि निश्चयेन अस्माभिः तस्मात् मुक्तैः भवितव्यम्। अतः पिण्डदानादिभिः तेषां मुक्तिः अस्ति। पितरः सन्ति, तेषां पितॄणां मुक्तिः भवति। एवं तेषां कृपाप्रसादः लभ्यते। अनन्तरं कृपाप्रसादेन वंशवृद्धिः, अविच्छिन्ना सन्ततिः च जायते। वयं शास्त्रेषु पश्यामः मातृदेवो भव, पितृदेवो भव, एतत् सर्वं किमर्थं देवतातुल्यम् उच्यते? अर्थात् तेषाम् अस्माकं जीवने महद् योगदानमस्ति। तृतीयमस्ति भूतयज्ञः, चतुर्थं भूतयज्ञः। तो भूतयज्ञः इत्युक्ते संसारे बहवः लघु लघु प्राणिनः सन्ति, क्रीमि कीटादयः सन्ति, पतंगाः सन्ति, पतंगानि। एतेषां सर्वेषां कृते, पिपीलिकादीनां कृते, अन्यजनानां कृते, वृक्षादीनां कृते अस्माभिः यत्किमपि किञ्चित् करणीयम्। अस्माकं तदपि योगदानम् आवश्यकं भवति। अहं पश्यामि बहवः प्रातः काले किञ्चित् चूर्णं, गोधूमचूर्णं स्वीकृत्य बहिर्गच्छन्ति, काश्चन मातरः अथवा अन्ये। यत्र यत्र पिपीलिकानां स्थानं भवति, छिद्रं, तत्र गत्वा चूर्णं स्थापयन्ति। केषाञ्चन नियमः अस्ति, प्रतिदिनं भोजनान्ते एकां रोटिकां स्वीकृत्य बहिर्गत्वा शुनकम् आहूय तेभ्यः, शुनकेभ्यः ते रोटिकाः यच्छन्ति। केचन अन्यप्राणिनां कृते केषाञ्चन नियमः अस्ति। प्रतिदिनम्, अहं गुजराते यदा आसम् अहं दृष्टवान्, प्रातः काले मन्दिरस्य पुरतः देवदर्शनं सर्वं तत्सर्वं समाप्य अनन्तरं बहिः काश्चन गावः तिष्ठन्ति स्म। कश्चन एकः तृणं, हरिततृणं विक्रीणाति स्म। ततः किञ्चित् तृणपुञ्जं स्वीकृत्य तेभ्यः दानम्, अर्थात् तेषां नित्यक्रमः। एतत् सर्वमस्ति भूतयज्ञः। प्राणिनां कृते अस्माभिः यत्किमपि काचित् सेवा क्रियते तत्सर्वम् अस्ति, भूतयज्ञः अस्ति। जीवदया, अहिंसा, पशुपक्षिणां कृते नीडनिर्माणम्। अनन्तरं जनवरी मासे विशेषतः उत्सवः भवति, जनाः पतंग उड्डयनं कुर्वन्ति, वाताटं। तस्मिन् समये पक्षिणां बहु हानिः भवति, तदा केचन तत्र स्पेशली तदेव कुर्वन्ति, तेषां जीवानां कृते कल्याणकार्यं। तादृशं सर्वमपि कार्यं भूतयज्ञे आगच्छति। तुलसी पूजा, अश्वत्थ पूजा, एतद् वृक्षाणां पूजा। एवं अस्माकं मनस्सु सर्वेषां कृते समानः व्यवहारः, आदरः उत्पद्यते। तेन हृदये अस्माकं काचित् एका विशेष श्रद्धा उत्पद्यते, हृदयं शुद्धं भवति। एतत् सर्वम् अग्रे गत्वा बहु कार्याय भवति। नृयज्ञः इत्युक्ते किं? तर्हि अतिथिसत्कारः, अन्नदानम्, अन्नक्षेत्रसञ्चालनं, वस्त्रवितरणं,
कंबलादि शीतकाले कंबलादि दानं, धर्मशाला निर्माणं, गेस्ट हाउसेस तथा तादृशं, वापी निर्माणं, कूप निर्माणं, तत्र जलं पातुं कचित् व्यवस्था इत्यादीनि बहूनि कार्याणि सन्ति। एतेन नृयज्ञः सम्पाद्यते। नृयज्ञः वृक्षारोपणादिभिः अपि भवति। अहं श्रुतवान् अस्मि केषाञ्चन सङ्कल्पः भवति, तादृशक्षेत्रेषु मार्गे विशेषतः जनाः गच्छन्ति अथवा पशून् चारयितुं गच्छन्ति, तत्र तत्र वृक्षारोपणं कुर्वन्ति छायां प्राप्तुं, तदपि पुण्यकार्यमेव अस्ति। अतः एतादृश सर्वाणि कार्याणि नृयज्ञे आगच्छन्ति। पञ्चयज्ञानां तात्पर्यं किमस्ति? स्वस्मिन् स्वस्य विकासेन वयं स्वहृदयस्य विस्तारं कुर्मः। अस्माकं हृदये प्रेमवर्धनं भवति, अस्माकं हृदये पवित्रा भावना वर्धते। यदा मम हृदये पवित्रा भावना भवति, तदा मम हृदयस्य किरणानि, पवित्र किरणानि, वेव्स यदा प्रसरति, तदा मम समक्षं विद्यमानाः ये सन्ति परिवारजनाः, तेषुपि परिवर्तनम् आगच्छति। एवं यदि गृहे सर्वेषां जीवने परिवर्तनम् अस्ति, तर्हि तस्य गृहस्य औरो प्रभावः, तेजः, ओजः अन्य गृहेषु सर्वेषां गृहाणाम् अस्ति चेत् संपूर्ण ग्रामे, ग्रामे अस्ति चेत् संपूर्ण राज्ये इति चिन्तयामः। अतः तस्मिन् राज्ये कदापि दुर्भिक्षं न भवति, कदापि दुःखं न भवति, सर्वे परस्परं कलहं न कुर्वन्ति। एतेषां यज्ञानां प्रभावः अस्ति इति एकः। द्वितीयं किमस्ति? सर्वेषां कृते, अर्थात् सर्वान् प्रति अस्माकं मनसि काचित् एका उच्च भावना उत्पद्यते। अतः वयं सर्वेषां सर्वदा हितमेव इच्छामः, अहितं कदापि न इच्छामः। एवं चेत् किं भवति? यदा अध्ययनं कुर्मः, यथा ईशावास्यमिदगुं सर्वं यत्किञ्च जगत्यां जगत् इति पठामः, तदा ईशावास्यं, तदानीमेव ईशावास्यम् इति केवलम् अर्थज्ञानेन सर्वत्र ईशदर्शनं न भवति। अर्थं ज्ञात्वा यदि विचिन्त्य जीवने तस्मिन् विषये किमपि आचरणं कर्तुम् इच्छामः, तर्हि एतानि सर्वाणि कर्माणि येषां द्वारा अस्माकं मनःशुद्धिः भवति, हृदयशुद्धिः भवति, तदा तत् ज्ञातुं, तत् कर्तुं सरलं भवति। अतः वासुदेवः सर्वमिति कथनेन सर्वत्र वासुदेव दर्शनं न भवति। वासुदेव दर्शनं कर्तुम् अस्माकं हृदये प्रथमं हृदयस्य वैशाल्यं, हृदयस्य पावित्र्यम् आनेतव्यं भवति। एवं नित्यकर्माणि अस्तु। नैमित्तिक कर्म किं? गृहशान्तिः, सत्यनारायण पूजा, विश्वशान्तिः, विश्वशान्तिं निमित्तीकृत्य किमपि कर्म, यथा कोरोना काले शान्त्यर्थम्। इदानीं वाराणस्याम् एकः प्रखर महाराज अस्ति, सः लक्षचण्डी यागं करोति। तस्य कामना का इत्युक्ते कोरोना, विश्वतः कोरोना शान्तिः भवतु, कोरोना गच्छेत्, निर्मूलनं भवेत्। एवम् एतादृशानि यानि कर्माणि सन्ति, नैमित्तिक कर्माणि सन्ति। काम्यकर्म इत्युक्ते किं? कस्यचित् पुत्रः नास्ति, पुत्रम् इच्छति, पुत्रेष्टियागं करोति, तो काम्यकर्म अस्ति, पुत्रेष्टियागः। तद्वत् पर्जन्ययागः, अग्निहोत्रादि कार्याणि, कृषि वाणिज्यादि कार्याणि, एतानि सर्वाणि कार्याणि सन्ति काम्यकर्माणि सन्ति, सकामकर्माणि सन्ति। प्रतिषिद्धं कर्म इत्युक्ते किं? मा हिंसात् सर्वभूतानि, वेदाः वदन्ति। मधुमांसं च वर्जयेत्, अर्थात् सर्वभूतानां कृते कदापि हिंसा आचरणं न करणीयम्। मधु इत्युक्ते मदिरापानं, मांसं च न भक्षणीयं, मांसभक्षणं करोति चेत् जीवहत्या भवति, जीवहत्या निवृत्तिः प्राप्तव्या चेत् मांसभक्षणं त्यक्तव्यं, न करणीयम्। एवं एतानि असत्यभाषणं, छलं, कपटः, क्रोधः,
एतानि बहूनि कर्माणि सन्ति यानि कर्माणि निषिद्धानि सन्ति जीवने एतत् कृतं चेत् सदा सर्वदा दुःखमेव प्राप्यते सुखस्य कदापि तत्र आगमनस्य चान्स् अपि न भवति अवसरः अपि नास्ति अतः एतानि सर्वाणि प्रतिषिद्धकर्माणि भवन्ति प्रायश्चित् कर्म इत्युक्ते किम् अज्ञानेन ज्ञात्वा अथवा क्रोधादि कारणेन कश्चन अपराधः कृतश्चेत् अपराधशान्तये प्रायश्चित् कर्माणि भवन्ति एवं एतानि सर्वाणि कर्माणि अस्माभिः दृष्टानि पंचविध कर्माणि साम्प्रतं किमस्ति वक्तुम् एकं वदामि एतत् एकं वाक्यम् एकम् आचरितं चेत् एतानि सर्वाणि कार्याणि कर्माणि बहु स्पष्टतया अवगन्तुं शक्यन्ते श्रूयतां धर्म सर्वस्वं श्रुत्वा चैवावधार्यताम् आत्मनः प्रतिकूलानि परेषान्न समाचरेत् धर्म सर्वस्वं श्रूयतां धर्मस्य सारः सर्वस्वम् एतद् एतावता मया कर्म स्वनुष्ठीयतां विषये यत्किमपि उक्तं तस्य सारांशः सारः तत्त्वं किम् इत्युक्ते धर्म सर्वस्वं धर्मसारः इत्युक्ते किम् आत्मनः प्रतिकूलानि परेषां न समाचरेत् आत्मनः इत्युक्ते स्वस्य कृते यथा मम कृते यत् किमपि प्रतिकूलम् प्रतिकूलम् इत्युक्ते यद् अनुकूलं नास्ति सुखकरं नास्ति प्रतिकूलम् इत्युक्ते दुःखकरम् अनुकूलम् इत्युक्ते सुखकरं प्रतिकूल वेदना दुःखम् अनुकूल वेदना सुखम् इति तर्कशास्त्रे उच्यते अतः यत्किमपि प्रतिकूलम् उदाहरणं यथा कोऽपि किञ्चित् कठोर वचनेन यदि वदति तर्हि किं रोचते तद् सदा सर्वदा प्रश्नः भवति नैव रोचते यदि कोऽपि कठोर वचनैः मां वदति मह्यं न रोचते तर्हि अहं यदि कठोर वचनेन वदिष्यामि वा वदामि तर्हि किम् अन्येभ्यः तद् रोचेत नैव अतः मह्यं यद् न रोचते तद् अन्येभ्यः अपि न रोचते इत्युक्ते मह्यं यद् रोचते तद् अन्येभ्यः अपि रोचेत इति धिया इति बुद्ध्या तथा आचरणं करणीयं भवति तदेव अस्ति तस्य अर्थः किम् इत्युक्ते तानि यानि कर्माणि यानि अस्माकं कृते प्रतिकूलानि सन्ति तानि कर्माणि तेषां कर्मणाम् आचरणम् अन्यैः सह न करणीयम् एवं कुर्मः चेत् किं करणीयं किं न करणीयं किम् आवश्यकं सर्वं स्पष्टं भवति इति एषः तृतीयः अंशः तृतीयं वाक्यं यद् तदुदितं कर्म स्वनुष्ठीयताम् इति द्वितीयं वाक्यम् अत्र सम्पूर्णं भवति तृतीयं वाक्यं वयम् अनन्तरं द्रक्ष्यामः तेन ईशस्य अपचितिः विधीयतां तत् सम्पूर्णं कर्मयोग कथनं भवति अग्रिमवाक्ये कोऽपि किमपि प्रष्टुम् इच्छति चेत् प्रष्टुं शक्यते तस्मात् पूर्वं लघु प्रार्थनां कृत्वा एकवारं समापयामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ स्वामीजी शेयर समापयति वा आं समापयामि अद्य अहं चिन्तयामि सर्वेषां कृते किञ्चित् शास्त्रस्य सामान्य परिचयः इत्युक्ते मनसि किञ्चित् कष्टकरं स्यात् अहं चिन्तयामि कारणं जीवने इदानीम् आचरणं नास्ति अतः अवगन्तुं किञ्चित् कष्टं भवति अहं यद्यपि किञ्चित् सरलं कृत्वा वक्तुं प्रयासं कृतवान् परन्तु न जानामि सफलता अस्ति वा नास्ति इति सम्यक् अवगमनम् अस्ति कस्यापि अवगमनं नास्ति एतद् इतोपि सरलतया
वक्तव्यम् इति अस्ति चेत् भवन्तः चाट् आम्। बाक्स् मध्ये लिखन्तु अथवा स्वामीजी समीपं प्रष्टुमपि शक्नोति अन्ते। इतः परं कदाचित् अन्ते दशनिमेषान् वयं किञ्चित् दशनिमेषपूर्वं समापयामः चेत् केऽपि प्रष्टुम् इच्छन्ति चेत् समयः भवति खलु। उत्तमं स्वामीजी। अग्रिम शुक्रवासरात् एवं कर्तुं शक्यते। हिंदी भाषायामपि प्रष्टुं शक्नुवन्ति, संस्कृतेन आमामाम्। अथवा हिंदी भाषायां प्रष्टुं शक्नुवन्ति। आङ्ग्लेयेन पृच्छन्ति चेत् अहं यत् वदामि तस्य अनुवादं करिष्यति कोऽपि। आङ्ग्लेय वेदान्तः न वक्तव्यः स्वामीजी। हिन्द्या उत्तरं दातुं शक्यते। मम आङ्ग्लेये कष्टमस्ति। हिंदी भाषां सर्वे जानन्ति, अत्र हिंदी अपि जानन्ति, संस्कृतमपि अवगच्छन्ति, एते सर्वे अवगच्छन्ति। सर्वे बहु वदन्ति, भवान् संस्कृतेन एव कृपया वदतु। संस्कृत शास्त्रभाषां श्रुत्वा किञ्चित् अस्माकं सर्वेषां परिचयः भवेत् खलु। रेकार्डिंग प्रेषितुं शक्यते वा? रेकार्डिंग प्रेषयामि, किन्तु स्थिरं ये वर्गं पुनः श्रोतुं शक्नोमि। तेषां कृते एव प्रेषयामि, अन्यथा इदानीं वयं पुनः श्रोतुम् इच्छामि। प्रेषयामि अहं पश्यामि कति जनाः स्थिरम् आगच्छन्ति इति। तदपि अस्ति कुमारजी। आं जी। अत्र भवताम् उपायः